अथत्रयोदशोऽध्यायः अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतत् विदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतत् यो वेत्ति तं प्राहु क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यदृक् यद्विकारी यताश्च यत् स च यो यत्प्रभवश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधै पृथक् ब्रह्मसूत्रपदैर्चैव हेतुमाद्भिर्विनिश्चितैः महाभूतानि अहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संगातश्चेतना धृतिः एतत्क्षेत्रं समासेन सविकारं उदाहृतम् अमानित्वम् अदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम् आसक्तेरनभिषङ्गः पुत्रधारा गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वा हारर्तिर्जनसमासदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यत् अतो अन्यता ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा अमृतमस्तुते अनादेमत् परमं ब्रह्म न सत्तन्नाशदुच्यते सर्वतः पाणिपादं ते तत्सर्वतोक्षिशिरोमुखम्
सर्वता श्रुतिमाल्लोके सर्वम् आवृत्य तिष्ठसि इति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् आशक्तं सर्ववृक्षैव निर्गुणं गुणभोक्त च बहिरन्तश्च मा भूतानाम् अचरं चरम् एव च सूक्ष्मात्तदभिज्ञेयं दूरस्थं चातीके च तत् अविभक्तं च भूतेषु विभक्तम् इव च स्थितम् भूतभोक्तृच्च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तं एतद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्धि अनादि उभावसि विकारमश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजाङ्गुणान् कारणं गुणसङ्गोऽस्य सद्यसद्यो निजन्मसु उपदृष्टा अनुमन्ता च वर्ता भोक्ता महेश्वरः परमात्मेति चापन्तो देहेऽस्मिन् पुरुषा परः ये एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वता वर्तमानोऽपि न स भूयो अभिजायते ज्ञानेनात्मनि पश्यन्ति केचित् आत्मानम् आत्मना अन्ये शङ्केन योगेन कर्मयोगेन चापरे अन्ये त्वमेवम् अजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्ये त्वा मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि वरतर्षभा समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् विनश्यन्तं या पश्यति सा पश्यति समं पश्यन् हि सर्वत्र समावस्थितं ईश्वरम्
नंस्ते आत्मनात्मानं ततो याते परां गतिं। प्रकृतये च कर्माणि क्रियमाणानि सर्वशः या पश्यति तदात्मानं अकर्तारं स पश्यति। यदा भूता पृथग्भावं एकस्तम् अनुपश्यति तथा एवा च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वा निर्गुणत्वं परमात्मायम् अव्ययम् शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्य आकाशं नोपलिश्यते सर्वत्रावस्थितो देहे तत्त्वानोपलिप्यते। यथा प्रकाशयस्ति एकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्रि तथा क्षित्रं प्रकाशयन्ति भारत। क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नामत्रयोदशोऽध्यायः।